दशमस्कन्धः अथैकपञ्चाशत्तमोऽध्यायः। 51st chapter रागं कल्याणी। श्रीशुक उवाच तं विलोक्य विनिष्क्रान्तम् उज्जिहानमिवोडुपम् दर्शनीयतमं श्यामं पीतकौशेयवाससं श्रीवत्सवक्षसम्भ्राजत्कौस्तुभामुक्तकन्दरम् ऋतुदीर्घचतुर्बाहुं नवकञ्जारुणेक्षणम् नित्यः प्रमुदितं श्रीमते सकपोलं शुचिस्मितं मुखारविन्दं बिभ्राणं स्फुरन्मकरकुण्डलम् वासुदेवो ह्ययमिति पुमान् श्रीवत्सलाञ्छनः चतुर्भुजः अरविन्दाक्षः वनमालीयति सुन्दरः लक्षणे नारदः प्रोक्तैः नान्यो द्रवितुमर्हति निरायुधः चलन् पद्भ्यां योत्स्येनेन निरायुधः इति निश्चित्य यमनः प्राद्रवन्तं पराङ्कम् अन्वदावज्जिगृक्षुस्तं दुरापम् अपि योगिना हस्तप्राप्तमिवात्मानं मरिणा सपदे पदे नीतो दर्शयत दूरं यवनेशोऽद्रिकन्दरं पलायनं यदुकुले जातस्य तव नोचितम् इति क्षिपन् अनुगतो नैनं प्रापता शुभः एवं क्षिप्तोऽपि भगवान् प्राविशद्गिरिकन्दरम् सोऽपि प्रविष्टः तत्र अन्यं शयानं ददृशे नरम् नन्वसौ दूरमानीय शेते माम् इह साधुवत् इति मत्वाच्युतं मूढः तं पदा समताडयत् स उत्थाय चिरं सुप्तः शनैरुन्मील्यलोचने दिशो विलकयन् पार्श्वे तमद्राक्षीरवस्थितम् सदावत्तस्य रुष्टस्य दृष्टिपातेन भारत देहजेनाग्निना दग्धो भस्मसादभवक्षणात् राजोवाच को नाम स पुमान् ब्रह्मण्य कस्य किं वीर्य एव च कस्मात् गुहां गतः शिष्ये किं तेजो यवनार्दनः श्रीशुक उवाच स इक्ष्वाकुकुले जातः मान्दातृतनयो महान् उचुकुन्द इति ख्यातः ब्रह्मण्यः सत्यसङ्गरः स याचितः सुरगणैः इन्द्रादिरात्मरक्षणे असुरेभ्यः परित्रस्तैः तद्रक्षां सोऽकरोच्चिरम् लब्ध्वा गुहं ते स्वपालम् मुचुकुन्दं मता ब्रुवन् राजन् विरमतां कृच्छ्रात् भवानः परिपालनात् नरलोके परित्यज्य राज्यं निगतकण्टकम् अस्मान् पालयतो वीरकामास्ते सर्व उज्जिताः सुधामहिष्यो भवतो न्यात्तयोमात्यमन्त्रिणः प्रजाश्च तुल्यकाली ज्ञानाधुना सन्ति कालिताः कालो बलीयान् बलिना भगवान् ईश्वरोऽव्ययः प्रजा कालयते क्रीडन् पशुपालो यथा पशून् परं वृणीष्म भद्रं ते ऋते कैवल्यवद्दिनः एक एवेश्वरस्तस्य भगवान् विष्णुरव्ययः एवमुक्तः स वै देवानभिवन्द्य महायशाः अशैष्टगुहाविष्टो निद्रया देवदत्तया स्वापं यातं यस्तु मध्ये बोधयेत् त्वामचेतनः सत्त्वया दृष्टमात्रस्तु भस्मी भवतु तत्क्षणात् यवनेव स्मृतानीते भगवान् सात्वतर्षभः आत्मानं दर्शयामास मुचुकुन्दाय धीमते तम्माल्योक्य घनश्यामं पीतकौशेयवाससं श्रीवत्सवक्षसं भ्राजत् कौस्तुभेन विराजितं चतुर्भुजं रोचमानं वैजयन्त्या च मालया चारुप्रसन्नवदनं स्फुरन्मकरकुण्डलं प्रेक्षणीयं नृलोकस्य स अनुरागस्मितेक्षणम् अपि च वेसन्मत्त मृगेन्द्रोदारविक्रमम् पर्यपृच्छन् महाबुद्धिः तेजसा तस्य दर्शिनः शङ्कितः शनकैराजा दुर्दर्शमिव तेजसा मुचुकुन्द उवाच को भवानिह सम्प्राप्तो विपिने गिरियक्वरे पद्भ्यां पद्मपलाशाभ्यां विचरसि उरुकण्टके किंचित् तेजस्विना तेजः भगवान् वा विधावसुको सूर्यस्तोमो महेन्द्रो वा लोकपालो परोऽपि वा मन्ये त्वां देवदेवानां त्रयाणां पुरुषर्षभं यद्वारसे गुहाद्वान्तं प्रदीपः प्रभया यथा शुश्रूषतामभ्यलीकम् अस्माकं नरपुङ्गव सुजन्म कर्म गोत्रं वा कथ्यतां यदि रोचते वयं तु पुरुषव्याघ्र इक्ष्वाकाः क्षत्रबन्धवः मुचुकुन्द इति प्रोक्तः यौवनाश्वात्मजः प्रभो चिरप्रजागरश्रान्तो निद्रयोपहतेन्द्रियः श्रेयस्मिन् विजने कामं केनापि उत्थापितोऽधुना सोऽपि भस्मीकृतो नूनं मात्मीयेनैव पाप्पना अनन्तरं भवान् श्रीमान् लक्षितः मित्रशातनः
तेजसा ते विशिष्टेन भूरि द्रष्टुं न शक्नुमः अतोजसो महाभागमाननीयोऽसि देहिना एवं सम्भाषितो राज्ञा भगवान् भूतभावनः प्रत्याह प्रहसन्वान्या मेघनाद गभीरया श्रीभगवानुवाच जन्म कर्माभिधानेन सन्ति मे सहस्रशः न शक्यन्ते अनुसङ्ख्यातुम् अनन्तत्वात् त्वयापि क्वचित् रचांसि विमने पार्थिवान्युरुजन्मभिः गुणकर्माभिधानान्येन मे जन्मानि करिचित् कालत्रयोपपन्नानि जन्म कर्माणि मे नृप अनुक्रमन्तो नैवान्तं गच्छन्ति परवर्षयः तथापि यद्यतनान्यङ्ग श्रेष्वगततो मम विज्ञापितो गिरिञ्चेन पुराहं धर्मगुप्तये भूमेर्भारायमानानाम् असुराणां क्षयाय च अवतीर्णो यदुकुले गृह आनकदुन्दुभे वदन्ति वासुदेव इति वसुदेवसुतं किमाम् कालनेमिर्हतः कंसः प्रलम्बाद्याश्च सद्विषः अयं शयवनो दग्धो राजन्ते तिक्तचक्षुषा सोऽहं तवानुग्रहार्थं गुहामेतामुपागतः प्रार्थितः प्रचुरं पूर्वं त्वयाहं भक्तवत्सलः परान्निश्वराजश्चे सर्वान् कामान् ददामि ते मां प्रपन्नो जनः कश्चित् न भूयो अर्हति शोचितुम् श्रीशुक उवाच इत्युक्तस्तं प्रणम्याय मुचुकुन्दो मुदान्विदः ज्ञात्वा नारायणं देवं गर्गवाक्यम् अनुस्मरन् मुचुकुन्द उवाच विमोहितोऽहं जन ईशमायया तुदीया त्वां न भजन्ति नर्तदृक् सुखाय दुःखप्रभवेषु सज्जते ये गृहेषु योषित् पुरुषश्च वञ्चितः लब्ध्वा जनो दुर्लभमत्र मानुषम् कथञ्चिदव्यङ्गमयत् ततो नग पादारविन्दं न भजत्य सन्मतिः गृहान्तकोपे पतितो यथा पशुः अमेष कालोजित निष्फलो गतो राजश्रियो नद्दमदस्य भूपतेः मर्त्यां बुद्धेः सुततार कोशभूषु आसज्जमानस्य दुरन्त चिन्तया मर्त्यात्मबुद्धेः सुतदार कोशभूषु आसज्जमानस्य दुरन्त चिन्तया कलेवरेऽस्मिन् खटकुड्यसन्निभे निरूढमानो नरदेवैत्यकम् वृतोरते भाष्पपदात्यनीकपैः गां पर्यटन्त्वा गणयन् सुदुर्मदः प्रमत्तमुच्चैः इति कृत्य चिन्तया प्रवृद्धलोभं विषयेषु लालसम् त्वम् अप्रमत्तः सहसाभिपद्यसे क्षुल्लेलिहानो अहिरिवा कुमन्तकः पुरारतैर्हेम परिष्कृतैश्चरन्मतङ्गजैर्वा नरदेव संकितः स एव कालेन दुरत्ययेन ते कलेवरो कृमिभस्मसंकितः निर्जित्य दिक्चक्रमभूतविग्रहो परासरस्तः समराजवन्दितः गृहेषु मैथुन्यसुखेषु योषितः क्रीडामृकः पूरुषैः शमीयते करोति कर्माणि तपस्सु निष्ठितो निवृत्तभोगस्तदपेक्षया तत् पुनश्च भूयोऽयम् अहं स्वराडिते प्रवृत्तदर्शो न सुखाय कल्पते भवापवर्गो भ्रमतो यदा भवेत् जनस्य दर्ह्यच्युत सत्संगो समागमः सत्सङ्गमो यर्हि तदैव सङ्गतौ परावरेशे त्वयि जायते मतिः मन्ये ममानुग्रहैषते कृतो राज्यानुबद्धापगतो यदुच्छया यः प्रार्थ्यते साधुभिरेकचर्यया वनं विविक्षद्भिरखण्डभूमिपैः न कामयेऽन्यं तव पादसेवनात् अकिञ्चनः प्रार्थ्यतमादरं विभो आराध्य कस्त्वां व्यपवर्गदं हरे वृणीत आर्यो परम् आत्मबन्धनं तस्मात् धृज्याशिषैष सर्वतो तदस्तव सप्तगुणानुबन्धनाः निरञ्जनं निर्गुणमद्वयं परं त्वां व्यक्तिमात्रं पुरुषं व्रजाम्यकम् चिरमिह वृजिनार्थस्तप्यमानोऽनुजातापैः अवितृषषडमित्रो लब्धशान्तिः कथञ्चित् शरणद समुपेतस्मत्पदाब्जं परात्मन् अभयमृतमशोकं पाहि मा पापन्नमीश श्रीभगवानुवाच सार्वभौम महाराज मतिस्ते विमलोर्जिता परैः प्रलोभितस्यापि न कामैर्विहता यतः प्रलोभितो वरैर्यत्वम् अप्रमादाय विद्धि तत् न धीर्मय्येकभक्ता नामाशीर्भिर्विद्यते क्वचित् जानानाम भक्तानां प्राणायामादिभिर्मनः अक्षीणवासनं राजन् दृश्यते पुनरुत्थितम् विचरस्व महीं कामं गय्यावेशितमानसः अस्त्वेव नित्यदा तुभ्यं भक्तिर्मय्यनपायिने छात्रधर्मस्थितो जन्तून् यवती मृगयादिभिः
समाहितस्तत्तपसा जह्यगम् मदुपाश्रितः जन्मन्यनन्तरे राजन् सर्वभूतसुहृत्तमः भूत्वा द्विजवरस्त्वं वै मापयिष्यसि केवलम् इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां दशमस्कन्धे उत्तरार्धे मुचुकुन्दस्तुतिर्नाम एकपञ्चाशत्तमोऽध्यायः। श्रीहरये नमः, श्रीहरये नमः, श्रीहरये नमः। गोपिका जीवनस्मरणं गोविन्द गोविन्द।